सर्वेषां कृते मदीय नमस्कारान् निवेदयामि। वागर्थविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। गतवर्गे वैवस्वत मनुः इति मनुः आसीत्। वैवस्वत मनुः आद्यः महीक्षिताम् आद्यः आसीत् इति उक्त्वा तस्य महत्त्वं महत्त्वपूर्ण उदाहरणेन उपमालङ्कारेण कालिदासः वर्णितवान् इति वयं दृष्टवन्तः। महत्त्वपूर्णः मनुः वैवस्वत मनुः, महत्त्वपूर्णः प्रणवः, एवं वयं दृष्टवन्तः। इदानीम् अद्यतन श्लोकं पश्यामः। तस्य अनुवर्तनमेव अस्ति। तत्पूर्वं कालिदासस्य एकाम् उक्तिं स्मृत्वा श्लोकं प्रति आगच्छामः। विद्याम् अभ्यसनेनेव प्रसादयितुम् अर्हसि। विद्याम् अभ्यसनेन इव प्रसादयितुम् अर्हसि। तात्पर्यार्थः कः? अभ्यसनेन अभ्यासेन निरन्तर अभ्यासेन यं विषयं वयं पठामः, यं ग्रन्थं वयं पठामः, तस्य विषयस्य अथवा तस्य ग्रन्थस्य परिपूर्ण ज्ञानं, स्पष्ट ज्ञानं निश्चयेन भवति इति तस्य वचनस्य तात्पर्यमस्ति। अतः वयमपि पठामः, अलङ्कारशास्त्रस्य विषये पठामः, प्रारम्भे उपमालङ्कारस्य विषये पठामः, निरन्तरं तस्मिन् विषये वयं चिन्तनं कुर्मः, पठनं कुर्मः, तस्मिन् विषये अस्माकं मित्रैः सह सम्भाषणं कुर्मः। एवं यदा कुर्मः तदा यं विषयं वयं ज्ञातवन्तः सः विषयः स्पष्टतया दृढतया अस्माकं मनसि तिष्ठति। अद्यतन श्लोकः पूर्वं प्रणवः छन्दसामिव इति उक्तवान्। वैवस्वत मनुः विषये उक्त्वा तदन्वये शुद्धिमति प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दुः इंदुः क्षीरनिधाविव। इंदुः क्षीरनिधौ इव क्षीरनिधाविव। अस्मिन् श्लोके अपि उपमालङ्कारः अस्ति। तदन्वये पूर्वस्मिन् श्लोके वैवस्वत मनुः इति महीक्षिताम् आद्यः वैवस्वत मनुः आसीत् इति उक्तवान् कालिदासः। स्यां परम्परायां तस्मिन् कुले तस्मिन् वंशे तदन्वये अत्यंत पवित्र शुद्ध वंशे शुद्धिमती तदन्वये अत्यंत पवित्रे वंशे कुले प्रसूतः। कः प्रसूतः? दिलीपः इति। राजेन्दुः प्रसूतः। तदन्वये शुद्धिमति प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दुः इंदुः क्षीरनिधाविव। तस्मिन् अन्वये तदन्वये पूर्वस्मिन् श्लोके वैवस्वत मनुः नाम महीक्षिताम् आद्यः आसीत् इति उक्तवान् कालिदासः। अतः अत्र तदन्वये नाम वैवस्वत मनोः
वंशे इत्यर्थः। शुद्धिमती तदन्वये, अत्यंत पवित्र वंशे, शुद्धे वंशे कः जातः? दिलीपः प्रसूतः नाम जातः। सः कीदृशः? शुद्धिमत्तरः, अत्यंत पवित्रः। कथम् इव इति कालिदासः उदाहरणरूपेण वक्तुम् इच्छति। यदा एकम् उदाहरणं ददाति, सामान्यकविः नाम एक सामान्यम् उदाहरणं भवेत्, किन्तु सः एषः कालिदासः तु महाकविः किल। उदाहरणपूर्वं सः सम्यक् विचिन्त्य उदाहरणम्, अत्यन्तं समीचीनम् उदाहरणं ददाति। इदानीं पूर्वस्मिन् श्लोके प्रणवः छन्दसामिव इति उक्तवान्। महत्वपूर्णः वैवस्वतमनुः महत्वपूर्णे कुले वंशे जातः अस्ति इदानीं दिलीपः। एषः कीदृशः? इदानीं दिलीपः प्रसूतः जातः, एषः शुद्धिमत्तरः इति विशेषणपदेन कालिदासः तस्य महत्त्वं सूचयति। किन्तु इतोपि दिलीपस्य महत्त्वम् उदाहरणेन निवेदयितुम् इच्छति, प्रतिपादयितुम् इच्छति। इदानीम् उदाहरणस्य परिशीलनं कुर्मः। इन्दुः क्षीरनिधाविव, इन्दुः क्षीरनिधौ इव। इन्दुः नाम चन्द्रः, वयं जानीमः। क्षीरनिधौ, क्षीरसागरे इव नाम क्षीरसागरे इन्दुः इव। यथा क्षीरसागरे इन्दुः प्रसूतः समागतः, तथा अस्मिन् वंशे तदन्वये प्रसूतः दिलीपः प्रसूतः। अत्र वैशिष्ट्यं किं? केवलम् उपमालङ्कारदृष्ट्या अंशचतुष्टयदृष्ट्या परिशीलनं कुर्मः। दिलीपविषये सः वर्णयति, अतः दिलीपः अत्र उपमेयम् अस्ति। उदाहरणरूपेण ददाति इन्दुः, अतः इन्दुः उपमानम् अस्ति। सादृश्यं किं? प्रसूतः, दिलीपः प्रसूतः, इन्दुः प्रसूतः इव इति उपमावाचकम् अस्ति। अतः स्थूलरूपेण पश्यामः, उपमालङ्कारस्य अंशचतुष्टयमपि अत्रापि अस्ति। अतः अस्मिन् श्लोके उपमालङ्कारः अस्ति। किन्तु अस्माभिः किञ्चित् दीर्घतया चिन्तनं परिशीलनं करणीयं, श्लोकस्य विषये विमर्शः करणीयः। पश्यतु, इन्दुः क्षीरनिधौ इव इति। क्षीरनिधि शब्देन कालिदासः एकं संदेशं निवेदयति। क्षीरसागर मथनं यदा कृतवन्तः,
देवाः असुराः पक्षद्वयेपि ते प्रयत्नं कृतवन्तः। तदा क्षीरसागरात् विभिन्न वस्तूनि अपूर्व अमूल्य वस्तूनि समागतानि इति कथां वयं जानीमः। क्षीरसागरमथनेन क्षीरसागरात् अद्भुतानि वस्तूनि समागतानि इति वयं जानीमः। तत्र एकः इन्दुः नाम चन्द्रः, एवं कौस्तुभमणिः, ऐरावतः, उच्चैश्रवाः, एवं विभिन्न वस्तूनि समागतानि। लक्ष्मीः, अन्तिमे किमागतम्? अमृतम् आगतम्। यद्यपि अन्य अमूल्य वस्तूनि सन्ति, तेषाम् अपेक्षया उत्कृष्ट वस्तु अमृतमेव किल। इन्दुः अपि सुधांशुः इति वदामः, तत्रापि अमृतत्वम् अस्ति, किन्तु अमृतमस्ति पूर्णरूपेण, पूर्णतया अमृतत्वम् अस्ति, किन्तु अंशरूपेण चन्द्रे अमृतत्वमस्ति। अतः कालिदासः चिन्तितवान् इन्दुः क्षीरनिधौ इव इति यदा वदामि, इन्दुः नाम चन्द्रः, प्रथमं चन्द्रः आगतः, अग्रे रामचन्द्रः आगमिष्यति, श्रीरामचन्द्रस्य अवतारः भविष्यति। अतः तत्पूर्वं यथा क्षीरसागर संदर्भे चन्द्रः प्रथमम् आगतः, उत्कृष्ट वस्तु चन्द्रः, सुधांशुः अस्ति सः आगतः, अनन्तरम् अमृतम् आगतम्। एवमेव सुयोग्यः दिलीपः नाम राजेन्दुः प्रथमं सूर्यवंशे मनुवंशे वैवस्वत मनुवंशे प्रसूतः जातः आगतः। अग्रे साक्षात् रामचन्द्रः श्री नारायणस्य अवतारः साक्षात् आगमिष्यति इति रामावतारस्य निवेदनं करोति कालिदासः। कारणं किम्? वेद वेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेदसादासीत् साक्षात् रामायणात्मना इति एकः श्लोकः अस्ति। रामायणं वाल्मीकिना विरचितं रामायणं साक्षात् वेदः एव। यथा वेदः महत्त्वपूर्णः तथा रामायण। अतः वेदसारः साररूपेण रामायणम् आगतम्। रामायणस्य नायकः अस्ति रामः, वेदनायकः अस्ति, वेदपुरुषः अस्ति श्रीमन्नारायणः। अतः वेदसाररूपेण यः ग्रन्थः अस्ति रामायणग्रन्थः, तस्य ग्रन्थस्य प्रधानपुरुषरूपेण यः अस्ति श्री रामः, सः श्रीमन्नारायण मूर्ते अवतारपुरुषः, सः तस्यैव अवतारः, वेदपुरुषः नारायणः। अत्रापि रामायणस्य मूलपुरुषः अस्ति। अतः अग्रे अहं
रामस्य विषये निवेदनं करोमि, तस्य चरित्रस्य वर्णनं करोमि, तत् पूर्वम् अहं निवेदयामि। सामान्यं यदा अवतारः भगवतः अवतारः भवति तत् पूर्वं वातावरणस्य अनुकूल्यम् आवश्यकम्। सामान्यं चिन्तयन्तु, कृषिक्षेत्रे यदा कृषकाः कृषिकार्यं कुर्वन्ति, आरम्भे एव बीजवपनं न कुर्वन्ति। तत् पूर्वं किं कुर्वन्ति? कर्षणं कुर्वन्ति। द्विवारं त्रिवारं कर्षणं कृत्वा, जलसेचनं कृत्वा, यदा भूमिः पक्वतां याति तदा बीजवपनं करोति, अनन्तरं सस्यानां वर्धनं भवति। एवमेव राम अवतारात् पूर्वं क्षेत्रं यत्र सः यस्मिन् वंशे श्रीरामः अवताररूपेण आगमिष्यति, तस्मिन् वंशे कीदृशाः धार्मिकाः राजानः सन्ति सः प्रथमं वर्णयति। दिलीपः, रघुः, अजः, दशरथः, अनन्तरं रामः। एवं क्रमेण पूर्वं रामस्य आगमनपूर्वं धार्मिकाः राजानः आसन्। तेषां निरन्तरप्रयत्नः, धर्मचिन्तनं, धर्मकार्यम्, एवं बहुविध कार्येण तस्य फलरूपेण दशरथस्य पुत्ररूपेण आगमिष्यति श्रीरामचन्द्रः। एवं श्रीरामावतारं निवेदयितुम् इच्छति, किन्तु साक्षात् तत्र न निवेदयति, किन्तु उदाहरणरूपेण यदा निवेदयति तत्र स्थूलरूपेण पश्यति, रामावतारः इति अर्थः न आगच्छति। किन्तु सूक्ष्मतया यदा पश्यामः, किमर्थम् एवम् उदाहरणं दत्तवान् इति परिशीलनं कुर्मः, तदा वयं जानीमः। दिलीपः अपि राजेन्दुः, राजा इन्दुः इव, सः अपि इन्दुः एव। तत्रापि इन्दु मध्ये किमस्ति इति वयं दृष्टवन्तः। सुधांशुः इति उक्तवान्, अमृतत्वम् अस्ति एव, किन्तु पूर्णतया न। किन्तु पूर्ण अमृतम् अग्रे आगमिष्यति। अतः एषः अपि इन्दुः, तत्र अग्रे एषः राजेन्दुः, सः साक्षात् अमृतस्वरूपी रामः आगमिष्यति। तादृशं निवेदयितुमेव उदाहरणं दत्तवान् अस्ति। यदा रामायणं पठामः, रामायणे प्रप्रथम सर्गे संक्षेपरामायणम् इति वदामः, पूर्णतया रामचरित्रं संक्षेपेण वदति। तत्र प्रथमं नारदं परिपप्रच्छ वाल्मीकिः मुनिपुङ्गवम्। वाल्मीकिमहर्षिः मुनिपुङ्गवं नारदं पृच्छति, कोऽन्वस्मिन् सम्प्रदं लोके गुणवान् कश्च वीर्यवान्। एवं एतादृश गुणयुक्तः कः अस्ति अस्मिन् लोके इति यदा पृच्छति, तदा नारदः रामस्य विषये, रामस्य गुणविषये सम्पूर्णतया उक्त्वा रामचरितं वदति संक्षेपरूपेण। अतः एव तस्य प्रथमसर्गस्य नाम संक्षेपरामायणम् इति वदामः। रामो विग्रहवान् धर्मः, धर्मस्वरूपी सः। कारणं मनुः वदति धर्मो रक्षति रक्षितः इति। रक्षितः धर्मः, यः रक्षणं करोति तं रक्षति। अतः धर्मरक्षणम् एव प्रधानम्। अतः एव
वैकुंठे यः अस्ति, क्षीरसागरे यः अस्ति, सः एकं संकल्पं स्वीकृतवान्। श्रीमन्नारायणः एकं संकल्पं स्वीकृतवान् अस्ति। संभवामि युगे युगे, आत्मानं सृजामि इति एकं संकल्पं स्वीकृतवान्। किमर्थं, कदा? भगवद्गीतायां सः स्वयं उक्तवान्, यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। अतः भगवान् श्रीमन्नारायणः पूर्वमेव संकल्पं स्वीकृतवान् अस्ति। यदा यदा धर्मस्य ग्लानिः भवति, साधूनां कष्टं भवति, अधर्मस्य उत्कृष्टता भवति, दुष्टानां वर्धनं यदा भवति, धर्म संरक्षणार्थम् अहं स्वयं अवतारं करोमि, स्वीकरोमि, अहं सृजामि, आत्मानं सृजामि, संभवामि युगे युगे इति। अतः एवं भगवद्गीतायां भगवतः वाक्यानि पठित्वा संकल्पं ज्ञात्वा कालिदासः स्वमनसि सर्वं विचिन्त्य अग्रे रामचन्द्रः आगमिष्यति किल, तद् मया निवेदनीयं किल, कीदृशः सः? रामो विग्रहवान् धर्मः, रामो द्विर्नाभिभाषते, एकवाक्यं चेत् वाक्यपरिपालनं करोति, तादृशः महापुरुषः, तस्य विषये मया उल्लेखः करणीयः। अतः एकम् उदाहरणं स्वीकृतवान् अस्ति, इन्दुः क्षीरनिधौ इव। इन्दुः प्रथमम् आगच्छति, किन्तु अग्रे अमृतम् आगच्छति। अग्रे इदानीं प्रथमं दिलीपः, मम वर्णनदृष्ट्या चरित्रदृष्ट्या दिलीपस्य चरित्रं प्रथममस्ति, अग्रे आगच्छति रामस्य चरित्रम्। अतः गूढरूपेण गुप्तरूपेण सः अत्र निवेदयति रामावतारम्। एवं इन्दुः क्षीरनिधाविव इति एकम् उदाहरणं, सामान्यम् उदाहरणं न, अत्यन्तम् अर्थभरितम् उदाहरणम्। अतः एव उपमा कालिदासस्य इति वदामः। सामान्य अलङ्कारदृष्ट्या अंशचतुष्टयमस्ति, पश्यतु अत्रापि अंशचतुष्टयमस्ति। तादृशदृष्ट्या कविः कालिदासः न लिखति, न रचयति काव्यम्, अर्थगाम्भीर्यं भवति। अतः अस्मिन् श्लोके उपमालङ्कारः गाम्भीर्येण तिष्ठति। इन्दुः क्षीरनिधाविव। अत्र एकवारम् अलङ्कारदृष्ट्या पश्यामः। दिलीपः प्रसूतः तदन्वये, तस्मिन् वंशे दिलीपः प्रसूतः। दिलीपः इति उपमेयम् अस्ति। तदर्थम् एकम् उदाहरणं ददाति। इन्दुः चन्द्रः प्रसूतः, दिलीपः प्रसूतः, अनन्तरं चन्द्रः इन्दुः प्रसूतः। अतः प्रसूतः इति विषयः साधारणविषयः, असाधारणधर्मः अथवा सादृश्यम् इति वदामः। अनन्तरम् इव इति उपमावाचकम् अस्ति। यथा इन्दुः क्षीरनिधौ प्रसूतः, तथा राजेन्दुः दिलीपः
तदन्वये प्रसूतः इति। एवं उपमानम् उपमेयं सादृश्यम् उपमावाचकम् इति अंशचतुष्टयमपि सम्यक् अत्र विलसति। यत्र सादृश्यलक्ष्मीः उल्लसति द्वयोः तत्र उपमा इति लक्षणं दृष्टवन्तः। अतः अत्र अंशचतुष्टयमपि सम्यक् विलसति इति कारणेन अत्र उपमालङ्कारः। अग्रे इतोपि एकं श्लोकं पश्यामः। पूर्वं प्रणवः छन्दसामिव इति उक्तवान्। एवं वेदविषये अन्यम् एकम् उदाहरणं ददाति अन्यसन्दर्भे। सन्दर्भः कः इति चेत् दिलीपः स्वपत्न्या सुदक्षिणया सह गुरोः वसिष्ठस्य आश्रमम् आगच्छति। तदा गुरुः वसिष्ठः कुशलप्रश्नं पृच्छति। भवतः राज्ये सर्वे कुशलिनः वा? सर्वं पृच्छति। सः दिलीपः वदति, मम राज्ये सर्वे कुशलिनः, कारणं त्वद्ब्रह्मवर्चसम्। भवतः तपोबलेन फलेन सर्वे कुशलिनः इति निवेदयति। अनन्तरं स्वस्य आगमनस्य कारणं यदा वदति, वसिष्ठस्य पुरतः वदति, तदा सः वदति, यद्यपि अहं सन्तुष्टः, सर्वे जनाः सन्तुष्टाः, किन्तु मम एक दुःखमस्ति, मम अपत्यं नास्ति इति। तदा सः कारणं ज्ञात्वा वदति, कारणम् उक्त्वा तस्य परिहारः कः? एकः शापः अस्ति, भवन्तं शापात् मोचयितुम् इच्छामि, तदर्थं परिहारः करणीयः अस्ति। यदि परिहारं करोति शाप विमोचनं भवति, भवतः अपत्यं भवति इति। एवं सम्भाषणं भवति। तदा वसिष्ठः, गुरुः वसिष्ठः वदति, आराधय सपत्नीकः इति एकवाक्यं वदति। भवान् नन्दिनी नाम एका धेनुः अस्ति अत्र मम आश्रमे, तां नन्दिनीम् आराधय, पत्न्या सह भवान् आराधय इति आज्ञां ददाति। एषः तु महाराजः, एक धेनुः संरक्षणं तस्य कार्यं वा? एक सामान्यं कार्यम्। एकं सेवकं वदामः, सः तस्य पालनं करोति। एवं न चिन्तयति दिलीपः। कारणं यः वदति सः सामान्यः न, तपस्वी अस्ति, ब्रह्मर्षिः अस्ति। अतः तस्य वाक्यम् अत्यन्तं मूलयुक्तम् अस्ति इति सः मनसि चिन्तितवान्। तस्य वचनम् अनुसृत्य जीवनं करोति। सः वदति, गुरुः वसिष्ठः, नन्दिनी नाम धेनुः अस्ति किल, तस्याः परिपालनं करोतु, संरक्षणं करोतु। एतत् व्रतमस्ति। व्रतरूपेण पत्न्या सह नन्दिनी धेनोः संरक्षणं करोतु, परिपालनं करोतु। अस्तु इति अङ्गीकृतवान् अस्ति। आदेशं देशकालज्ञः शिष्यः शासितुः आनतः।
अत्र शासिता कः? वसिष्ठः। यः आज्ञां दत्तवान् सः वसिष्ठः। देशकालज्ञः अस्ति दिलीपः। अस्मिन् सन्दर्भे कः उक्तवान् अस्ति? कः आज्ञां ददाति? मम गुरुः, तपस्वी। अतः ब्रह्म ऋषिः अस्ति, तस्य वचनं निश्चयेन श्रोतव्यं, सदा श्रोतव्यं। कथं? विनयेन, आनतः, शिष्यरूपेण। सः गुरुः, अहं शिष्यः। तत्र गीतायां शिष्यस्तेहं साधिमां त्वां प्रपन्नम् इति कृष्णस्य पुरतः अर्जुनः उक्तवान् किल, भवान् गुरुः, अहं शिष्यः, मम उपदेशं करोतु इति। एवं शिष्यरूपेण गुरोः आज्ञां सः स्वीकृतवान्। कारणं गुरोः आज्ञां स्वीकृत्य, वचनं स्वीकृत्य यदि वयं कार्यं कुर्मः, अस्माकं कार्यसिद्धिः भवति। गुर्वष्टकम् इति आदिशङ्करेण कृतं स्तोत्रमस्ति। तत्र अन्तिमे फलश्रुतिमध्ये आदिशङ्कराचार्यः वदति, लभेत् वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नं। गुरोः उक्तवाक्ये यस्य मनः लग्नं तस्य किं भवति? वाञ्छितार्थं पदं ब्रह्मसंज्ञं पदं लभेत्। वाञ्छितार्थं यत् यत् इच्छति सर्वं मिलति। अत्यन्तम् उत्कृष्टं किमस्ति? ब्रह्मपदं, तदपि आगच्छति। यदि गुरोः वचनं मनसि अस्ति तर्हि सर्वं साध्यं भवति। नो चेत् ततः किं? गुरोरङ्घ्रिपद्मे मनः न लयं प्राप्नोति, तदा किं प्रयोजनं? ततः किं, ततः किं, ततः किं, ततः किं, तदा प्रयोजनं नास्ति। यदि गुरोः वचने मनः लयं प्राप्नोति तदा सर्वं साध्यं भवति। अतः साक्षात् गुरोः आज्ञाम् अनुसरति, आदेशं स्वीकरोति, तदनुगुणं जीवनं करोति आश्रमे। तत्र वसिष्ठः द्वयोः, नाम दिलीपः तस्य पत्नी, द्वयोः वासस्थानं प्रदर्शयति। अत्र वासं करोतु इति। कुत्र? आश्रमे गोशाला अस्ति तत्र। अनन्तरं यदा दिलीपः स्वभवने आसीत् तदा अत्यन्त मृदुशयने शयनं कृतवान्, किन्तु अत्र कुशशयने शयनं करोति। तादृशव्रतपालनं नाम यथा शास्त्रे उक्तं तथा अहं करोमि, स एव धर्मः। अतः तादृशं परिपालनं करोति। तस्य वर्णनं करोति कालिदासः। निर्दिष्टां कुलपतिना स पर्णशाला। पर्णशाला निर्दिष्टा, एषा पर्णशाला अस्ति, अत्र भवान् वासं करोतु पत्न्या सह। अतः सः रात्रौ तत्र वासं करोति, निद्रां करोति। तस्य काल यदि रात्रिकालः गतः इति कथं ज्ञातवान्? तत् शिष्याध्ययन निवेदितावसानाम्। तत्र आश्रमे पर्णशाला समीपे अन्यपर्णशाला मध्ये गुरोः वसिष्ठस्य शिष्याः अध्ययनं कुर्वन्ति।
अत्यंत उषःकाले उत्थाय वेदघोषं वेदपारायणं कुर्वन्ति। तस्य शब्दं श्रुत्वा ओ प्रातःकालः उषःकालः जातः अहम् उत्तिष्ठामि इति तावत्पर्यन्तं सः कुशशयने कुशंशयनेन कुशशयने निद्रां कृत्वा यदा वेदाध्ययनस्य आरम्भः जातः तदा उत्थितवान्। तावत्पर्यन्तं सः एवमेव प्रतिदिनं तस्य निशां नीनाय इति। अहं किमर्थम् उक्तवान्? एवम् अस्ति श्लोकः रघुवंशे 2 सर्गे 2 श्लोकः। तस्याः खुरन्यास पवित्रपांसुम् अप्सुलानां धुरिकीर्तनीया मार्गं मनुष्येश्वर धर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगच्छत्। अत्र दिलीपस्य पत्नी सुदक्षिणा धेनोः पूजनं कृत्वा यदा वनं प्रति प्रेषयति प्रथमं धेनुः गच्छति, पृष्ठतः एषा गच्छति, सुदक्षिणा गच्छति। धेनोः मार्गम् अनुसरति का? सुदक्षिणा। तस्याः धेनोः मार्गं गमनमार्गं मनुष्येश्वर धर्मपत्नी अत्र सुदक्षिणा दिलीपस्य पत्नी सुदक्षिणा अन्वगच्छत् अनुसरति अनुगच्छति स्म। अतः अत्र सुदक्षिणा धेनोः मार्गम् अनुसरति पृष्ठतः गच्छति इति। अत्र उदाहरणं किं दत्तवान्? एतत् सामान्यं कार्यम्। एकः पुरतः गच्छति, पृष्ठतः अन्यः गच्छति। किन्तु अत्र एतत् कार्यं सामान्यं कार्यं न। व्रतरूपेण एकं कार्यम्, उत्तमं कार्यं गुरोः आज्ञया सपत्नीकः दिलीपः करोति, पतिः करोति, पत्नी अपि करोति। गुरोः आज्ञां पालयति दिलीपः सुदक्षिणा च। अतः गुरोः वचनम् अत्यन्तम् उत्कृष्टं वचनमस्ति, सामान्यवाक्यं न। अतः गुरोः आज्ञा अस्ति, तस्य पालनं मम धर्मः। अतः गुरोः वचनानुसारं कार्यं करोति। कथमिव? श्रुतेः अर्थं स्मृतिः अन्वगच्छति। श्रुतेः अर्थं, श्रुतिः नाम वेदः। अपौरुषेयः वेदः, वेदाः अपौरुषेयाः। मनुष्य प्रयत्नेन आगतः न, ईश्वरेण प्रदत्तः वेदः। अतः एव अपौरुषेयः इति वदामः। अपौरुषेयः वेदः तदेव प्रधानम् अस्ति, प्रमाणम् अस्ति, शब्दप्रमाणम् इति वदामः। वेदो धर्ममूलं, वेदोऽखिलो धर्ममूलम् इति वाक्यानि सन्ति। धर्मस्य मूलमस्ति वेदः। अतः यदि मूलं वृक्षस्य दृढीकरणं भवेत् चेत् कदा भवति? यदि मूलं दृढं भवति। एवमेव मूलं वेदः अस्ति, तस्मात् आगच्छति। यथा मूलात् वृक्षः आगच्छति, मूलबलेन यथा वृक्षः तिष्ठति, एवं वेदप्रमाणरूपेण वेदवाक्यानां भावेन अर्थभावेन अर्थगाम्भीर्येण स्मृतयः तिष्ठन्ति। अतः वेदप्रमाणात्
बहिः न गच्छन्ति स्मृतिग्रन्थाः। स्मृतयः साक्षात् वेद तात्पर्यमेव प्रतिपादयन्ति। अतः यथा स्मृतयः मनुस्मृतिः, याज्ञवल्क्यस्मृतिः, नारदस्मृतिः एवं बहुविधस्मृतयः सन्ति। अतः सामान्यं स्मृतिः इति उक्तवान्। यथा स्मृतिः वेद मार्गम् अनुसरति तथा सुदक्षिणा धेनोः मार्गम् अनुसरति। एवं वेद विषये कारणं सर्वप्रधानम् अस्माकं धर्मस्य प्रधान प्रमाणमस्ति वेदः। अतः तादृश प्राधान्यम् अस्ति एतस्मिन् कार्ये। केवलं धेनुः गच्छति पृष्ठतः सुदक्षिणा गच्छति इति न, प्रधानम् अस्ति, अत्यन्तं पवित्रमस्ति। अतः एतम् उदाहरणं वदति कालिदासः। अत्र स्थूलरूपेण पश्यामः, तस्याः मार्गम् अन्वगच्छत् नाम सुदक्षिणा तस्याः नाम अत्र नन्दिन्याः मार्गम् अन्वगच्छत्, पृष्ठतः गतवती। श्रुतिः अस्ति, श्रुतेः अर्थम्। स्मृतिः श्रुतेः अर्थं यथा अन्वगच्छति तथा सुदक्षिणा धेनोः मार्गम् अनुगच्छति। सुदक्षिणा अत्र उपमेयम्, उपमानं स्मृतिः। सुदक्षिणा अनुगच्छति सामान्यधर्मः, अत्रापि अस्ति अनुगच्छति, स्मृतिः अनुगच्छति। सुदक्षिणा कम् अनुगच्छति? तस्याः मार्गं, नन्दिन्याः मार्गम् अनुगच्छति। स्मृतिः कम् अनुगच्छति? अर्थं, श्रुतेः अर्थम् अनुगच्छति। यथा स्मृतिः श्रुतेः अर्थम् अनुगच्छति तथा सुदक्षिणा तस्याः नन्दिन्याः मार्गम् अनुगच्छति। एवम् अत्र उपमालङ्कारः प्रयुक्तः, किन्तु सामान्य रूपेण तस्य अर्थः न, गभीरतया चिन्तनं कृत्वा पदप्रयोगं कृतवान् अस्ति कालिदासः। अतः तस्य पठनेन वयम् आनन्दम् अनुभवामः। निरन्तरम् एतादृश श्लोकानां पठनेन अनिर्वचनीयम् आनन्दं वयम् अनुभवामः। पठनेन वा श्रवणेन वा निश्चयेन वयम् आनन्दम् अनुभवामः। एवम् अद्य श्लोकद्वयं दृष्टवन्तः। अग्रिमवर्गेषु इतोपि अन्य श्लोकान् अपि परिशीलनं कुर्मः। तावत्पर्यन्तं पुनः नमस्कारम् उक्त्वा विरमामि। नमस्कारः।